गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् श्लोकमुत्रज्ञयोरेवमन्तरं चक्षुषा భూత ప్రకృతి ఎవరైతే జ్ఞాన దృష్టిచే ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క భేదమును మరియు భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతిని తెలుసుకుంటారో వారు పరమ పదమును చేరుకుంటారు క్షేత్ర క్షేత్రజ్ఞయోరేవం क्षेत्रक्षेत्रज्ञयोरेवम् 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 अन्तरम् अन्तरम् ज्ञानचक्षुषा ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवमन्तरं चक्षुषा भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च ये ये विदुर्यान्ति ते विदुर्यान्ति ते परं परं ये विदुर्यान्ति ते परं ये विदुर्यान्ति ते परम् भूतप्रकृतिमोक्षं च ये विदुर्या ये विदुर्यन्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् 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 अन्तरम् अन्तरम् ज्ञानचक्षुषा ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च ये ये विदुर्यान्ति ते विदुर्यान्ति ते परं परम् ये विदुर्यान्ति ते परम् ये विदुर्यान्ति ते परम् भूतप्रकृतिमोक्षम् च ये विदुर्यान्ति ते परम् भूतप्रकृतिमोक्षम् च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरे क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम, ये विदुर्यान्ति ते परम, क्षेत्रक्षेत्रज्ञयोरेवम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षम् च ये विदुर्या प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञान चक्षुषा, चक्षुषा। भूतप्रकृतिमोक्षम् च ये विदुर्यान्ति ते परम् ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षम् च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरम् ज्ञानचक्षुषा भूतप्रकृतिमोक्षञ्च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् क्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्

क्षेत्रक्षेत्रज्ञयोरे क्षेत्रक्षेत्रज्ञयोरेवक्षुषा भूतप्रकृतिमोक्षं च ये वि दुर्यान्ति ते परम् भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्

क्षेत्रक्षेत्रज्ञयोरेवमन्तरं चक्षुषा भूतप्रकृतिमोक्षं च परम् क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये वि ते परम् क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये वि दुर्यान्ति परम् क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवमन्तरं ज्ञान चक्षुषा भूतप्रकृतिमोक्षं च विषत्रक्षेत्रज्ञयोरेवमन्तरम् चक्षुषा भूतप्रकृतिमोक्षं च ये वि ते परम् क्षेत्रक्षेत्रज्ञयोरेवमन्तरम् ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये वि ते परम् क्षेत्रक्षेत्रज्ञयोरेवुषा क्षेत्रक्षेत्रज्ञयोरेव मन्तरुचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु